उमासहस्रं चतुर्थस्तवकः आध्यात्मिकविभूतयः गीतवृत्तम्। अमृतांशुबिम्बसारात् भूयोऽपि विनिर्गतो भृशं सूक्ष्मः सारो गौरीवदनाद्दरहासो हरतु दुःखजालं नः। कुलकुण्डे प्रणुवन्ति चेतन्ते हृदि समस्तजन्तूनां मूर्धनि विचिन्तयन्ति मृत्युञ्जयमहिषि विजयते भवति। तेजो जलान्नसारैस्त्रयो नवो मूलहृदयमस्तेषु आकाते निष्पन्ना स्त्रैलोक्यव्यापिकेऽम्बदेहवतां पूर्णे शरीरशिल्पे द्वारेण ब्रह्मरन्ध्रसंज्ञेन नाडीपथेन गत्वा तैजसमनुमाविश्य मेयबले अंशेनाविश्यादौ यासि पुनस्तं ततश्च निर्यासि मार्गाभ्यां द्वाभ्यात्वं नाड्यः पश्चात् पुरश्च सिद्धाभ्यां यातायातविहारे मातस्तस्मिन् भवत्युपाधिस्ते आरभ्य मस्तकस्थलं मामूलाधारमस्थिपञ्जरिका नूतनुषु विहरन्तीं त्वाम् उपाधिवीनाकृते जगन्मातः सादृश्यात् कुण्डलिनीं परोक्षवादः प्रिया प्रभाषन्ते नभसश्रीषद्वारा प्रवहन्तीं य इह विग्रहे शक्तिम् अनुसन्दधाति नित्यं कृतिनस्तस्येतरैरलं योगैः सर्वेषु विशशितुल्यं निर्गच्छसि तुल्यमम्बभुवनानां ज्ञाता चेदसि शक्त्यै न ज्ञाता चेद्भवस्यहं कृत्यै अवतरणं ध्यातं चेत् आरोहणमद्भुतं भवेच्छक्तेः यस्मिन्निदं शरीरं भवति महद्वैद्युताग्नियन्त्रमिव आरोहणमध्यातृषु हृदयेऽहङ्कारमात्रनिष्पत्यै तदनु शरीरमिदं स्यात् सुखाय दुःखाय वा यथा भोगं या व्यक्तिता जनिमता महङ्कृतिः सकलभेददी भूमिः पृथगिव तवाम्बिके सा सत्यैवोपाधिसंशयाद्भान्ति एतामाहुरविद्यां बीजं संसारवृक्षराजस्य सर्वरसफलयुतस्य प्रारब्धजलेन देवि दोहदिनः व्यक्तित्वाच्चकदेहे निम्ने कुल्येव जनिमता मातः प्रवहत्यनारतं ते शक्तिश्चित्राणि देवि तन्माना सारमपामनुभूतं हृदयस्थं सूरयो विदुश्चित्तं श्रेष्ठं प्राणं केचन पञ्चानिलमूलभूतमाहुरिमं मन एव चित्तसंज्ञं व्यवहरतां विभजनानभिज्ञानां कविलोकव्यवहारस्तदधीनस्तत्त्वधीर्भवत्यन्या तदनाहतस्य विलसत् दक्षिणतोदहरनामकगुहायां चित्तं कुलकुण्डात्ते काप्यनुगृह्णाति देवि रश्मिकला चित्तमनुश्लिष्टं ते कलयाङ्गुष्ठप्रमाणमिव भासा दर्पणममलब्रह्मा प्रतिबिम्बाकर्षकं शिवे भवति अन्तरमावर्ताभं प्रतिबिम्बमाकायमेतदीशस्य अङ्गुष्ठाभं प्राहुर्मानेनोपाधिचैत्यभासस्ते दम्पत्योर्वां रूप प्रतिबिम्बो चक्षुषो शिवे भवतः कुलकुण्डे हृदये चाप्यरूपयोरेव कश्चिदुल्लासः चित्तमणियो वित्तं य इदं मूल्ये प्रपञ्चतोऽप्यधिकं हृदयगुहायां निहितं जानीते सा विजहाति बहिराशाः अप्राप्ता मूर्धानं हृदयात् सम्प्रस्थिता धृता नाड्या त्वदुचिरुक्ता बुद्धिस्त्वयि निष्ठा भवति देवि तन्निष्ठा अन्नमयाणुं प्राप्तं धीज्योतिश्चन्द्रमार्गमिव तेजः परिभाष्यते महेश्वरी मन इति संकल्पसंभवस्थानं
सङ्कल्पे सङ्कल्पे चिच्छक्तिं मनसि विस्फुरन्तीं त्वां य उपास्ते स जनस्ते गृह्णाति महेशवल्लभे चरणम् आधारचक्रशयने ममेह निद्रां विहाय विचलन्तीं गीतय एताः परमाम् उपतिष्ठन्तां जगद्विभो कान्तं समाप्तं च प्रथमं शतकम्।